ప్రార్థన చేయండి, స్మరణ చేయండి. మీ యొక్క ఆచార్యులను, గురువులను, కులదేవతను ప్రార్థన చేయండి. பக்தர்கள் எல்லாருமே தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ, ஸ்மரணை பண்ணுங்கோ. உங்களுடைய ஆச்சாரியனை, குலதெய்வத்தைய பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ, ஓம் அஸ்மத் பரமகுருப்யோ நமஹ, ஓம் அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ, ஓம் அஸ்மத் சர்வகுருப்யோ நமஹ. प्रणम्य शिरसा देवं नारायणमशेषगं रमा वक्षोजकस्तूरी पंकमुद्रित वक्षसं श्रियः पतिमहं वन्दे श्रीवैकुण्ठनिकेतनं पंचरात्र प्रवक्तारं माद्यं नारायणं गुरुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये. భక్తాదులందరూ ప్రాణాయామాన్ని ఆచరించండి. భక్తர்கள் எல்லாரும் ప్రాణాయామత பண்ணுங்கோ. సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప ముద్రలో వకాందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల నామధేయ నక్షత్రము, మనసులో సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం రానివారు అమ్మవారిని, స్వామివారిని ప్రార్థన చేయండి. భక్తர்கள் எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய अभिवृद्ध्यर्थम धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम मनोवांछता फल सिद्ध्यर्थम राजद्वारे राजमुखे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा. पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆಧಾರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನ ಪಾದಪದ್ಮಗಳನ್ನು ಭಜಿಸುತ್ತಾ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗ್ತಾ ಇದ್ದೇವೆ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗ್ತಾ ಇದ್ದೇವೆ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಅರ್ಚಕ ವರೇಣ್ಯರು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂತಹ ಪ್ರತ್ಯಕ್ಷವಾಗಿಯೋ ಪರೋಕ್ಷವಾಗಿಯೋ ಅವರೆಲ್ಲರಿಂದಲೂ ಕೂಡ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ. ನಮ್ಮೆಲ್ಲರನ್ನ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅತ್ಯಂತ ಉತ್ಸಾಹದಿಂದ ವಿಶ್ವಾಸದಿಂದ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಪ್ರಚೋದಿಸಿದ್ದಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ಪಾಂಚರಾತ್ರ ಆಗಮ ಅನುಸಾರಿಯಾಗಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವಾದಿಗಳನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇರುವಂತಹದ್ದು. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ತದನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸುತ್ತಿದ್ದಾರೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿ, ಮನಃಶುದ್ಧಿಯನ್ನು ಸಂಪಾದಿಸಿಕೊಡುವ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದನ್ನು ನಾವು ನೋಡ್ತಾ ಇದ್ದೇವೆ.
ಒಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ಸ್ವಾಮಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ದೇವರು ಅತ್ಯಂತ ಸುಂದರವಾದ ರೀತಿಯಿಂದ ಅಲಂಕೃತರಾಗಿ ಭಕ್ತರ ಕೋಟಿಯನ್ನು ತಮ್ಮ ಕೃಪಾಪೂರ್ಣವಾದ ದೃಷ್ಟಿಯಿಂದ ಅನುಗ್ರಹಿಸುತ್ತಿದ್ದರೆ, ಮತ್ತೊಂದು ಕಡೆ ಅತ್ಯಂತ ಸುಂದರವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಗಳಿಂದ, ಬಂಗಾರದ ಆಭರಣಗಳಿಂದ, ಕಿರೀಟಾದಿಗಳಿಂದ, ಕೇಯೂರ ಕಂಕಣಾದಿಗಳಿಂದ ವಿರಾಜಿಸುತ್ತಾ ತಾಯಿ ಭಕ್ತ ಕೋಟಿಯನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಿದ್ದಾಳೆ. ಹೀಗೆ ಇವರಿರುವರು ಕೂಡ ಲೋಕದ ತಂದೆ ತಾಯಿಗಳಾಗಿರ್ತಕ್ಕಂಥವರು ನಮ್ಮೆಲ್ಲರನ್ನ ತಮ್ಮ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಮಾಡಿ ನಮ್ಮಿಂದ ಸಾಧನೆಯನ್ನು ಮಾಡಿಸುತ್ತಾ ನಮ್ಮನ್ನು ಉತ್ತಮ ಮಾರ್ಗದಲ್ಲಿ ಕರೆದುಕೊಂಡು ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ಧಿಯೋ ಯೋನಃ ಪ್ರಚೋದಯಾತ್, ಅತ್ಯಂತ ಉತ್ಕೃಷ್ಟವಾದಂತಹ ಜ್ಞಾನ, ನಮ್ಮನ್ನು ಭವಸಾಗರವನ್ನು ದಾಟಿಸುವಂತಹ ಜ್ಞಾನ ಏನಿದೆ, ಭಗವದ್ಜ್ಞಾನ, ಅಂತಹ ಜ್ಞಾನವನ್ನು ಪ್ರಸಾದಿಸು ಎಂಬುದಾಗಿ ತಾಯಿಯಲ್ಲಿ ಭಗವಂತನಲ್ಲಿ ನಾವು ಪ್ರಾರ್ಥಿಸೋಣ. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿ, ಮನಃಶುದ್ಧಿಯನ್ನು ಸಂಪಾದಿಸಿಕೊಡುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ, ಕಲಶದ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಕಲಶಸ್ಯ ಮುಖೇ ವಿಷ್ಣು ಕಂಠೆ ರುದ್ರಸಮಾಶ್ರಿತ. ಈ ಕಲಶ ಅನ್ನುವಂತಹದ್ದು ಬ್ರಹ್ಮಾಂಡದ ಪ್ರತಿನಿಧಿಯ ರೂಪದಲ್ಲಿರತಕ್ಕಂತಹದ್ದಾಗಿದೆ. ಸಮಸ್ತ ಬ್ರಹ್ಮಾಂಡದ ಪೂಜೆಯನ್ನು ಅರ್ಚಕ ವರೆಣ್ಯರು ಮಾಡ್ತಾ ಇದ್ದಾರೆ ಅನ್ನುವಂತಹ ಅನುಸಂಧಾನ. ಯಾಕಂದರೆ ಬ್ರಹ್ಮಾಂಡದಲ್ಲಿರುವಂತಹ ಸಕಲವನ್ನು ಕೂಡ ಈ ಕಲಶದೊಳಗಡೆ ಆಹ್ವಾನಿಸುವಂತಹದ್ದು. ಷಡಂಗ ಸಹಿತವಾದಂತಹ ಋಗ್ವೇದ, ಯಜುರ್ವೇದ, ಸಾಮವೇದ, ಅಥರ್ವ ವೇದಗಳನ್ನು ಸಪ್ತದ್ವೀಪಗಳಿಂದ ವಿರಾಜಿಸುವಂತಹ ವಸುಂಧರೆಯನ್ನು ಎಲ್ಲರನ್ನೂ ಕೂಡ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಕಲಶದಲ್ಲಿ ಮಂತ್ರಗಳನ್ನು देवी पुनति देव्यागादे मदन्तसधमार्चेषो वयज्ञस्यामपतयोरगीणा ईश्वानरो रश्मिभिर्मा पुनातो प्राणेने शिरोपयो भूः पृथिवी पयसापयोभिः रावरीयच्ये मा पुनीता बृहद्भिः सवितस्त्रिभिः वैशिष्ठैर्देव मन्नभिः अग्ने दक्षैः पुनाहिमा देवा पुनता नापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमाने रथ्येति संहृतकं रसं सर्वकं सपूतमस्ताति परिगमादरिश्वना पावमाने रथ्येति संहृतकं रसं मे सरस्वतीर्विहे रकं सर्पिर्मधोदकं पावमाने स्वस्तिगनि सुधाहि वयस्वतीः संहृतो रसः ब्रह्मणे समृतकं हितं पावमाने त्रिशन्तुनः कामान् समर्थयन्तुनः देवैः समाभृताः पावमाने स्वस्तिगरीः हि घृतश्रुतः विसंभृतो रसः ब्रह्मणे समृतकमहितेन देवा पवित्रेण आत्मानं पुनते सदा तेन साहस्रधारेण पावमान्यः पुनन्तु मां राजावत्यं पवित्रं सदोद्यामकमहिरण्मयं तेन ब्रह्मविदो वयं ब्रह्म पुनीमहे इन्द्रस्तु नीति सह मा पुनातो स्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु वेदामोर्जयन्त्या पुनातो भूर्भुवस्सुवः संयोरावृणीमहे गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकातु भेटज सन्नास्तद्विपदे पञ्चदुष्पदे ॐ शान्ति शान्ति शान्तिः.
द्वेष्टियं च वयं दृष्मः देवी आपः एषा महागर्भः तं महासुप्रीतमिति सुप्रीतं सुभृतमिति सुभृतं कर्मा देवेषु सुभृतैति सुभृतः रोजाते प्रतीकृतः वरुणस्य वासः प्रत्यस्त्वैति प्रतीरस्तः वरुणस्य वासः एषः असि एति धीमहि समिति संविते असि तेजः मयि धेहि अपहान्विते अचार्षं नृसेना समिति अलक्ष्मीः प्रयस्वारे अग्नेः एति अगमं तं महासमिति सृजा वर्चसायाः त्वा कीरिणा मन्यमानः अर्च्यां मर्त्यः दोहवेमि जातवेदगिरि जातवेदः यशः अस्मासु देहि प्रजाभिरिति प्राजाभिः अग्नेः अवदत्तमित्यवदा त्वम् अस्याः यस्मै त्वं सुपतैति सुकृते जातवेद इति जाता वेदः लोकाौ अग्नेः किणवः स्योऽहम् अश्विनौ पुत्रिणौ वीरवन्तमिति वीरावन्तं गोवन्तमिति गोवन्तं हरिं नदते स्वस्ति द्वैति स्विति पुत्रा सवसः अवृत्रन्नवकातक इति कापकातयः न त्वाम् इन्द्र अदिति ऋच्यते उक्षौक्ष इत्युक्षे उक्षे सोमः इन्द्रं ममादा नीथे नीथैति नीथे नीथे भगवानमिति मघ नमो सुदासायते इहं सबाधैति साधः पितरं न पुत्राः समानदक्षा इति समानदक्षाः अवसे हवन्ते अग्नेः रथेना तेजसा जातवेद इति जाता वेदः वीति रोचते रक्षो हेति रक्षाः अमेव जातन इत्यमेव जातनः अपः अन्विति अचारिषं रसेनासमिति अदृक्ष्महि पयस्वान् अग्नेः येति अगमं तं महासमिति सृजा वर्चसा वसुः वसुपतिरिति वसुपतिः अस्ति अग्नेः विभावसुरिति विभावसुः श्यामतेः सुमदाविति सुमदौ अपि त्वाम् अग्नेः वसुपतिमिति वसुपतिं वसूनाम् अभिपेति मन्देः अध्वरेषु राजन् त्वया वाजयन्तैति वाजान्यनः मा अभेदे श्यामा प्रस्तुतिः मर्त्यानां त्वाम् अग्नेः वाजसादममिति वाचा सादमं विप्राः वर्धन्ते सुष्टुतमिति सुश्रुतं सः महारास्वासुवीर्यमिति सुवीर्यम् अयं नः अग्निः वरिवः अयं रथः पुरः येतो प्रभिन्दन्निति प्रभिन्दन् अयं शत्रो न जयतो जर्हृणानः अयं वाजमो जयतो वाजसाताविति वाचा सातो अग्निनाः अग्निः समिति युध्यते कविः गृहपतिरिति गृहपतिः वाहव्यावाड् जुह्वास्यैति जुहोस्यः त्वं हि अग्नेः अग्निना विप्रः विप्रेण सन्नसख्या समिध्यते उदिते अग्नेः हृदयः तव भीति ज्योतिषा देवासुरा इति देवासुराः संयत्ता इति संयत्ताः सन्नते देवाः विजयमिति विजयम् उपयन्त इत्युपायन्तः अग्नौ वामं वसु सन्निति अदधत इदं पूर्णः भविष्यति यदि नः जेष्यन्ति इति तत् अग्निः नीति एकाभिगतेनावेति अक्रामत् तद् देवाः विदिच्छेति विदित्य अवरुरुत्समानाः इति वारुरुत्समानाः अन्विति आयन् तद् अस्य सहसा यदि अदिच्छन्तः सः अरोदित् यद् अरोदित् तद् रुद्रस्य रुद्रमिति रुद्रात्वं यद् अश्रु असि यदा तद् रजतं हिरण्यम् अभवत् तस्मात् रजतं हिरण्यम् अदक्षिण्याम् असृजमित्यस्रु
श्रोजां हीयः बर्हिषि ददाति पुरा अस्यां वत्सरादिति संवत्सरात् गृहे रुदन्ति तस्मात् बर्हिषि नादेयं अग्निः अब्रवीत् आगे असानि अथामः इदम् इति पुनराधेयमिति पुनः आधेयं ते केवलम् इति अब्रवन् ऋद्धवते खलु सः इति अब्रवीत् यः देवत्यमिति पते देवत्यम् अग्निम् आदधाता इत्यादधातै इति तं पूषायेति तेन पूषा आत्मोत् तस्मादेवोष्णावः उच्यन्ते तं द्रष्टायेति अधत्ता तेन दृष्टात्मोत् तस्मादेत्वात्राः बहवः उच्यन्ते तं मनोः येति अधत्ता तेन मनोः आत्मोत् तस्मात् मानव्यः इति प्राजाः उच्यन्ते तं धाता येति अधत्ता तेन धाता आत्मोत् संवत्सर इति संवत्सरः वै धाता तस्मात् संवत्सरमिति वत्सरं प्रजा इति प्राजाः बसवः अनुपेति जायन्ते यः एवं पुनराधेयस्येति पुनः आधेयस्यार्थिं वेदाभ्यति एव अस्य एवं बन्धुतां वेदा बन्धुमानिति बन्धुमाने भवति भागधेयमिति भागधेयं वै अग्निः आहितयिच्छाहितः समानः प्रजामिति प्राजा पशूनेयमानस्य उपेति दोत्साव उद्वास्येच्युतो भास्य पुनः येति भागधेयेनेति भागधेयेन एव समिति अर्धयति अथो इति साङ्गिः एव अस्य एषा पुनर्वस्वरिति पुनः वस्वो येति वै पुनराधेकस्येति पुनः आधेकस्य नक्षत्रं यत् पुनर्वसो इति पुनः वसो स्वाया एव येनं देवतायाम् आधायेत्याधाय ब्रह्मवत्यसेति ब्रह्मात्यसे भवति दर्भैः साति अयातयामत्वायेत्ययातयाम त्वाया दर्भैः दधाति अध्यैत्यद्भ्यः एव येनं ओषधेभ्य इत्योषधेभ्यः अवरुद्धेत्यवरुध्यायेति धत्तेः पञ्चकपाल इति पञ्चकपालः पुरोगासः भवति पञ्च वै ऋतवः ऋतुभ्य इत्यृतुभ्यः एव येनम् अवरुद्धे वारुध्यायेति धत्तेः परेति वै एराज्ञं पशून् वपति याज्ञम् उद्वासयत इत्युद्वासयते पञ्चकपाल इति पञ्चकपालः पुरोडासः भवति पाङ्गायज्ञः पाङ्गाः बसवः यज्ञ एव पशून् अवेति रुन्धेः वीराः वै एषः एवनाहं यः अग्ने उद्वासयत इत्युद्वासयते न वै एतस्य ब्राह्मणाः राजवगित्युराजवः पुरा अन्नमः अक्षण्य पञ्चायाज्ञानवाक्या इति याज्ञा अनवाक्याः भवन्ति पाङ्गा यज्ञः पाङ्गा पुरुषः देवान् एव वीरं निरवदायेति निः अवदाय अग्निं पुनः येति सतेः शताक्षरा इति शताक्षराः भवन्ति आयुः पुरुषासेन्द्रिय इति सदा इन्द्रियः आयुषि एव इन्द्रिये प्रमिते तिष्ठति यद् वै अग्निः आहित इत्याहितः न युध्यते यः भागधेयमिति भागधेयं निकामयमान इति निकामयमानः यत् आग्नेयं सर्वं भवति सा एव अस्या रुद्धिः समिति वै एतस्य गृहे वाक् सिद्ध्यते अग्ने उद्वासयत इत्युद्वासयते सः वाचं दृष्टामिति संदृष्टामिति समाः ईश्वराः परा भवितोरिति परा भवितोः विभक्तय इति विभक्तयः भवन्ति वाचः विधृत्य इति विधृत्यैः यजमानस्य पराभावाय विभक्तिमिति विभक्तिः करोति ब्रह्मा एव तत् अकः उपागंसो यजते यथा
विधानः तादृश एव तत् अग्निं प्रजयते निरति आहायथा वामं वसो विधानः प्रकाशमिति प्राणायाम् दिगमिषति तादृश एव तत् विभक्तिमिति विभक्तिमुहूत्वा प्रयाजेनावषटे करोति आयतनादित्यायतनात् एव नायेति यमानः वै प्रोढासा वसवायेते इति आहुतीत्याहुतिः यद् अभिधः प्रोढासो येते इति आहुति इत्याहुतिः होति यजमानौ एव उभयतः वसुभिरिति वसुभिः परीति गृह्णाति गृह्यति गृह्ययुः संभृतसंहार इति संभृता संहारः इति आहोनाभृत्या इति संभृत्याः संहारा इति संहाराः नाययोः कर्तव्यम् इति अथो इति खलु भृत्या इति संभृत्या एव संहारा इति संहाराः कर्तव्यम् ययोः यज्ञस्य समृद्ध्या इति समृद्ध्यै पुनः निष्कृत इति पुनः निष्कृतः रथः दक्षिणा पुनरुत्स्यूतमिति पुनः श्रूतं वासः पुनरुत्सृष्ट इति पुनः उत्सृष्टः अनड्वान् पुनराधेयस्येति पुनः आधेयस्य समृद्ध्या इति समृद्ध्यै सप्तादेः अग्नेः समिधैति सप्ताजिह्वाः इति अग्निहोत्रमित्यग्निहोत्रं जुहोति यत्र यत्रेति यत्र यत्र एव अस्यान्यक्तमिति ततः एव येनम् अवेति रुन्धेः वीरहेति वीराः वै एषः देवानाहं यः अग्निौ उद्वासयत इत्युतो वासयते तस्य वरुणः एव ऋणयादित्यनायात् आद्यवारुणमित्याग्निवारुणम् एकादशकपालमित्येकादशकपालम् अनुनिरदेववेत् यां च एव हन्ति या च अस्या ऋणयादितृणयादेतौ भागधेयेनेति भागायेन पीनाति न आत्यो येति ऋच्छति यजमानः भूमिः भूम्नाद्योः वरिणा अन्तरिक्षं महित्वेति महित्वा उपस्थयित्युपस्थयेतेः देवी अजितेः अग्निम् अन्नादमित्यन्नादम् अन्नाध्यायेत्यन्ना अध्यायायेति दधेयेति अयं गौः प्रश्ने अग्रमेत् असनत् मातरं पुनः वितरं च अर्गन्निति प्रायन् सुवादृगं सद् धामावीति राजति वागपतङ्गाय विश्वये प्रतीति अस्यावहाद्योभिरिद्योभिः अस्या प्राणादिति प्राणात् अपानतीत्यपानति अन्तः रतिरोचनाव्यति अख्यते महिला सुवायत्वा क्रुद्धा परोवपेति परा उपमानुना आख्यते अवत्या कल्पमिति सुकल्पम् अग्नेः तव पुनः उदिति दीपयामसि यत् ते मन्यपराप्तस्येति मन्यपराप्तस्य पृथिवीम् अन्विति ध्वसे आदित्याः विश्वे तद्देवाः वसवः च समाभरन्निति सम् आभरन् मनः ज्योतिः सताम् आच्छिन्नमिति विच्छिन्नो यज्ञं समिति इमां दधातु बृहस्पतिः धनुताम् इमं नः विश्वे देवाः इह नाजगन्ताः सप्तदेः अग्नेः समिध इति संविधा सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रियाणि सप्ताहोत्राः सप्तधेति सप्तधात्वा यजन्ति सप्तयोनिः येति वृणस्वाघृतेन पुनः ऊर्जा देववतस्व पुनः अग्नेः ईशा आयुषा पुनः नः पाहि विश्वदाहर्यानि देवतस्व अग्नेः बिन्वस्व धारया विश्वाप्स्निजेति विश्वाप्स्निजाः विश्वदाः परिलेखः सलेखैः सालेखः सुलेखैः सुलेखः
तेन आदित्याः आज्यं दुषाणाः वियन्तो केतः सुकेत इति सा केतः सुकेत इति सुकेतः तेन आदित्याः आज्यं दुषाणाः वियन्तो विवस्वान् अदितिः देव ज्योतिरिति देव ज्योतिः तेन आदित्याः आज्यं दुषाणाः वियन्तो भूमिः भूम्नाद्यो वरिणा इति आशिदेत्याशिजाय नमो येति दत्ते सर्पाः वै जीर्यन्तः अमन्यन्तः सा एतां कथन्निराकात्मवेयामन्त्रमवच्यते जीर्णाः तनोः वेति अघ्नता सर्पराज्ञया इति सर्पराज्ञयाः ऋग्भिरित्रिभिर्गार्हवत्यमिति गार्हवत्यं येति ददाति पुनर्नवमिति पुनः नवम् एवायेनम् अजरम् कृत्वा एति दत्ते अथो इति भूताम् एव पृथिवीम् अन्नाद्यमित्यन्नाहद्यं न उपेति अनमते सा एताम् ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಿದ್ದಾರೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿದಂತಹ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸಿದ್ದೇವೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಅರ್ಚಕ ವರೇಣ್ಯರು ಸ್ವಸ್ತಿ ಪ್ರಜಾಭ್ಯ ಪರಿಪಾಲಯಂತಾಂ ನ್ಯಾಯೇನ ಮಾರ್ಗೇಣ ಮಹಿಂ ಮಹಿಷಾಃ ಗೋಬ್ರಾಹ್ಮಣೇಭ್ಯ ಶುಭಮಸ್ತು ನಿತ್ಯಂ ಲೋಕಾ ಸಮಸ್ತ ಸುಖಿನೋ ಭವಂತು ಎಂಬುದಾಗಿ ಲೋಕಕ್ಕೆಲ್ಲ ಶುಭವನ್ನು ಕೋರುವಂತಹ ಮಂತ್ರಗಳೇನಿದ್ದಾವೆ ಅವುಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಎಲ್ಲರ ಒಳಿತನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇರುವಂತಹದ್ದು. ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಪುಷ್ಪಮಾಲೆ ಅದರ ಮೇಲೆ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸುತ್ತಾರೆ ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ. ನಂತರದಲ್ಲಿ ಶುದ್ಧೋದಕದಿಂದ ಅಭಿಷೇಕ, ಕೈಯಲ್ಲಿರುವ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಕೂಡ ಅರ್ಪಿಸುವಂತಹದ್ದು. ಅರ್ಪಿಸಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ಆ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನದಲ್ಲಿಯೇ ಅರ್ಪಿಸುವಂತಹದ್ದು ಅಥವಾ ಸಮೀಪದಲ್ಲಿಯೇ ಇರಿಸಿ ನಂತರ ಮಂಗಳಕರವಾದಂತಹ ಈ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟು ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊಳ್ಳಿಗೆ ಅರ್ಚಕ ವರೇಣ್ಯರ ಆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಿಸುತ್ತಾರೆ. ಮಂಗಳಕರವಾದಂತಹ ಈ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತದನಂತರ ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನೆರವೇರಿಸಿಕೊಳ್ಳುವಂತಹ ನಮ್ಮೆಲ್ಲರನ್ನ ವಿಶೇಷವಾಗಿ ಶ್ರವಣವಾದ ಭಕ್ತಿಯಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಅನ್ನದ್ಯಸ್ಯೇತ್ಯನ್ನಾದ್ಯಸ್ಯ ಅವರುದ್ಧ್ಯ ಇತ್ಯವರುದ್ಧೈ ಅಥೋ ಇತಿ ಅಸ್ಯಾಂ ಕೇವಾಯೇನಂ प्रतिष्ठितमिति प्रतिष्ठितं येति यते त्वा क्रुद्धावपेति परा उप इति आह अपेति नुते एव अस्मै तत् पुनः त्वा उदिति दीपयामसि इति आह मिति इन्धे येवायेनं यते मन्योपरोक्तस्येति मन्योपरोक्तस्य इति आह देवताभिः एवायेनं समिति भरति वीति वै एतस्य यज्ञः छिद्यते यः अग्निम् उद्वासयत इत्यतो वासयते बृहस्पतिवत्येति बृहस्पतिवत्याः च उपेति तिष्ठते ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव यज्ञं समिति दधाति विच्छिन्नमिति विच्छिन्नं यज्ञं समिति इमां दधातु इति आह सन्तत्या इति सन्तत्यैः विश्वे देवाः इह मादयन्तम् इति आह सन्तत्येति सन्तत्या एव यज्ञं देवेभ्यः अन्वितीति सति सप्तदेः अग्नेः समिध इति संगिता सप्तपाः इति आह सप्तसप्तेति सप्तादेव अस्य सप्तै सप्तधेति सप्तधा
अग्नेः प्रियाः तनुवाताः एव अवेति रुन्धेः पुनः ऊर्जा सहारय्या इति अभितः प्रोडासम् आहुति इत्याहुतिः जुहोति यजमानम् एव ऊर्जा च रय्या च उभयतः हरेति गृह्णाति आदित्याः वै अस्मात् लोकात् अमुल्लोकम् आयन्नेते अमुस्मिन् लोके भीति अदृश्यन्नेते इमं लोकं पुनः अभ्यवेत्येत्यभिअवेत्य अग्निम् आधायेत्याधायेत होते आर्धवन्नेते स्वर्गमिति सुवहागम् लोकम् आयन्नेयः पराचीनम् पुनराधेयादिति पुनः आधेयात् अग्निम् आदधीतेत्यादधीदासः एतान् होमान् जुहुयातेजाम् एव आदित्याहारध्यम् आत्मवन्नताम् एव रुध्नोति प्रयन्तकित्युपयन्तः अध्वरम् मन्त्रम् होते अग्नये आरे अस्मै इति च शृण्वते अस्य प्रत्नाम् अन्वितिजुरम् शुक्रम् जुजुरुक्रेः अक्रयः वयः सहस्रसामिति सहस्रसाम् ऋषिम् अग्निः मूर्धा दिवः ककुतपतिः पृथिव्याः अयम् अपाङ्गेतागंसि जिन्वति अयम् इह प्रथमः सायी सातृभिर्धातृभिः होता यजिष्ठः अध्वरेषु ईड्यः यम् अप्लवानः भृगवः विरुरुचरुति विरुचो परेरोधिक्तम् विभुवमिति विभुवम् विषे विष इति विषे विषेः उभावाम् इन्द्राग्नि इति इन्द्राग्निः आहवध्यैः उभाराधसः सह मादयध्यैः उभादारो इषाम् रगीणाम् उभावाजस्य सातये हुवेवाहम् अयम् ते योनिः ऋत्वियः यतः जातः अनोजधात तानन् अग्नेः यति रोह अथ नः वर्धयातयम् अग्नेः आयोगं श्रीपवसेः यति सुवा ऊर्जम् इषम् च नः आरे बाधस्व दुच्छुनाम् अग्नेः पवस्व अपा इति सो अपाः अस्मै इति वर्त्यः सुवीर्यमिति सो वीर्यं दधते पौषं दयिं मयि अग्नेः पावका रोचिषा बन्धया देव जिह्वया येति देवान् वक्षि यक्षि च सह नः पावकादिवः अग्नेः देवान् इह येति वः उपेति यज्ञं हविः च नः अग्निः शुचिव्रततम इति शुचिव्रततमः शुचिः विप्रः शुचिः कविः शुचिः रोचते आहुत इत्याहुतः उदिति अग्नेः शुचयः तव प्राः भ्राजन्तः ईरते तव ज्योतिवंशे अच्छयाः आयुक्ता इत्यायुदाः अग्नेः असि आयुः मेहे देहि वर्चोदा इति वर्च्यादाः असि वर्चः मेहे देहि तनोपा इति तनोपाः अग्नेः असि तनवां मे पाहि अग्नेः यत् मेहे तनवाः ऊनं तद् मेहे येति प्रणचित्रावसो इति चित्र वसः सत्येतेः पारम् असिज इन्धनाः वाहरतं हिमाः जुमन्त इति द्योमन्तः समिति धीमहि वयस्वन्तः वयस्कृतमिति वयः कृतम् यशस्वन्तः यशस्कृतमिति यशः कृतम् सुवीरास इति सुवीरासाभ्यम् अग्नेः सपत्नदम्भनमिति सपत्नदम्भनम् वरिष्ठे अधीति नागेः त्वमिति त्वम् अग्नेः सूर्यस्य वर्चसा अगथाः समिति ऋषीणां सुतेन समिति प्रियेण धाम्ना त्वम् अग्नेः सूर्यवर्चा इति सूर्यवर्चाः असि समिति माम् आयुषा वर्चसा प्रजयेति प्राजया समिति पश्यामि प्रजा इति प्राजाः
इड प्रजस इतिड प्रजसः मानवीः सर्वाः भवन्तु नः गृहे अम्भः स अम्भः महाभक्षीय स महाभक्षीय सः महाभक्षीय ऊर्जः ऊर्जं महाभक्षीय रेवतीः रमध्वम् अस्मिन् लोके अस्मिन् गोष्ठ इति गोष्ठे अस्मिन् क्षये अस्मिन् योनौ इह एव इतः मा अपेति गता भक्वीः मे भूयास्ता सकंहितेति संहिता असि विश्वरूपेति विश्वरूपी एति महाऊर्जा विषयेति गौपत्येनायेति रायः पोषेणात्र पोषपिटितहस्तपोषं महापुष्यासं मयि महारायः श्रयन्तः कुवेति त्वाग्नेवेति वैति दिवे दिवे दोषावस्तरिति दोषावस्तः धिया भयं नमः भरन्तायेति राजन्ताम् अद्धराणां भोगामिति गोपां कृतस्य दीदिवीं वर्धमानं श्वेतमेः सा नः पिता इव उनवे अग्ने सुपाजन इति सोपाजनः भवस्व नः स्वस्तये अग्ने त्वं नः अन्तमः उत राधा शिवः भवरुक्षः तं त्वाः ज्येष्ठादिदिवः सुम्नाय नूनं महे सखेभ्य इति सखेभ्यः वसुः अग्निः वसुश्रवा इति वसुश्रवाः अच्छा नक्षेद्युमत्तम इति द्युमते महारयं दाः ऊर्जा महावश्यामि ऊर्जा महावश्यता राजः पोषेण महावश्यामि राजः पोषेण महावश्यता इराः मधुकृतकिति मधुकृतः स्योनाः महायेति विशता इराः मदः सहस्रपोषमिति सहस्रपोषं महापुष्यासं मयि महारायः श्रयन्तः सोमानं स्वरणं प्रणोहे ब्रह्मणः पतेः कक्षीवन्तमिति कक्षीवन्तं या औषिजं कदाचन तरीः असेना इन्द्रासश्च सीतासुरे उपोपेत्युपा उपायितेनो मघवन्निति मघवन् भोजः इति लोके दानं देवस्य पृच्छते परिधि त्वाग्नेः पुरं वयं विप्रं सहस्राधीमहे दशत्वन्नमिति दशते वर्णं दिवे दिवे इति दिवे दिवे भेत्तारं भङ्गुरावत इति भङ्गुरावतः अग्ने गृहवत इति गृहपतेः सुगृहपतिरिति सुगृहपतिः अहं तया गृहपतिरेति गृहपतिनाः भूयासं गृहपतिरिति सुगृहपतिः मया त्वां गृहपतिरेति गृहपतिनाः भूयासं आदिशमित्यादिशं येति दासे तन्तरे ज्योतिष्मतीं ताम् आदिशमित्यादिशं येति दासे नमस्मै ज्योतिष्मतीं ते योऽवशीयायत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भाय ज्योतिष्मागस्तेजस्वानादपन्नभिदपन्ने दोषमानशोभनशोभमान कल्याणः
असामा उपप्रगन्तगित्युपप्रगन्तः ध्वरम् इति आह स्तोमो एवास्मै युनक्ति उपेति इति आह प्रजेति प्राजा वै पशवः उपेति इमं लोकं प्रजामिति प्राजा एव पशून् इमं लोकम् उपेति इति अस्य प्रत्नाम् अन्विद्युतम् इति आह सुवर्गैः सुभागः वै लोकः प्रत्नः सुवर्गमिति सुभागम् देवालोकं समारोहतीति सम् आरोहति अग्निः मूर्धा दिवः ककुते इति आह मूर्धानम् एव एनं समानानां करोति अथो इति देवलोकादिति देवालोकात् एव मनुष्यलोक इति मनुष्यलोके प्रतीति तिष्ठति अयं यः प्रथमः धातृभिरिति धातृभिः इति आह मुख्यमो एव एनं करोति उभावाः इन्द्राग्नि इति इन्द्र अग्निः आहुवज्जैः इति आह ओजः बलम् एव अवेति रुन्धे अयं ते योनिः ऋत्वियः इति आह पशवः वै रयिः पशून् एव अवेति रुन्धे षड्भिरिति षड्भिः उपेति तिष्ठते षड् वै पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति आरायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।
ಗೌರಿ